सर्वेभ्यः नमो नमः। अद्य वयम् अष्टम पाठं पठामः। पाठस्य नाम त्रिवर्णा ध्वजा। अत्र भारतस्य ध्वजा अस्ति त्रिवर्णा ध्वजा। ध्वजे त्रया वर्णा सन्ति, केसरवर्णा, श्वेतवर्णा, हरितवर्णा च। अधुना पाठस्य वाचनं। केचन बालकाः काश्चन बालिकाश्च स्वतन्त्रता दिवसस्य ध्वजारोहणसमारोहे सोत्साहं गच्छन्तः परस्परं संलपन्ति। देवेश, अद्य स्वतन्त्रतादिवसः। अस्माकं विद्यालयस्य प्राचार्यः ध्वजारोहणं करिष्यति। छात्राश्च सांस्कृतिककार्यक्रमान् प्रस्तोषयन्ति, अन्ते च मोदकानि मिलिष्यन्ति। डेविडः सूचे, जानासि त्वम् अस्माकं ध्वजा कीदृशा? सूची, अस्माकं देशस्य ध्वजा त्रिवर्णः इति। सलीमा, रुचे, अयं त्रिवर्णः कथं? रुचि, अस्मिन् ध्वजे त्रयः वर्णाः सन्ति, अतः त्रिवर्णः। किं त्वम् एतेषां वर्णानां नामानि जानासि? सलीमा, रुचे, अयं त्रिवर्णः कथं? रुचि, अस्मिन् ध्वजे त्रयः वर्णाः सन्ति, अतः त्रिवर्णः। किं त्वम् एतेषां वर्णानां नामानि जानासि? शलीमा, अरे केशरवर्णा, श्वेता, हरिता च एते त्रयः वर्णाः सन्ति। देवेश, अस्माकं ध्वजे एते त्रयः वर्णाः किं सूचयन्ति? शलीमा, शृणु, केशरवर्णा शौर्यस्य, श्वेता सत्यस्य, हरितश्च समृद्धेः सूचकाः सन्ति। सूची, किम् एतेषां वर्णानाम् अन्यदपि महत्त्वं? डेविड, आम्, कथं न। ध्वजस्य उपरि स्थिता केशरवर्णा त्यागस्य उत्साहस्य च सूचका, मध्ये स्थिता श्वेतवर्णा सात्विकताया च द्योतका, अधः स्थिता हरितवर्णा वसुन्धराया सुषमाया उर्वरतायश्च द्योतका। तेजेन्द्र, शुचे, ध्वजस्य मध्ये एकं नीलवर्णं चक्रं वर्तते। शुचि, आम् आम्, इदम् अशोकचक्रं कथ्यते। एतत् प्रगते न्यायस्य च प्रवर्तकं। सारनाथे अशोकस्तम्भः अस्ति, तस्मात् एव एतत् गृहीतम्। प्रणव, अस्मिन् चक्रे 24 अडाः सन्ति। मेरी, भारतस्य संविधानसभायां 12 जुलाई 1947 वर्षे समग्रतया अस्य ध्वजस्य स्वीकरणं जातम्। तेजेन्द्रः, अस्माकं त्रिवर्णध्वजा स्वाधीनतायाः राष्ट्रगौरवस्य च प्रतीका। अतएव स्वतन्त्रतादिवसे गणतन्त्रदिवसे च अस्य ध्वजस्य उत्तोलनं समारोहपूर्वकं भवति। अधुना पाठस्य विवरणम्। केचन बालकाः काश्चन बालिकाश्च स्वतन्त्रतादिवसस्य ध्वजारोहणसमारोहे सोत्साहं गच्छन्तः परस्परं संलपन्ति। अयं पाठः वार्तालापमाध्यमेन अस्ति। अत्र कस्यचित् विद्यालयस्य बालकाः बालिकाश्च स्वतन्त्रतादिवससमारोहस्य परिपालनार्थं विद्यालयं प्रति गच्छन्तः सन्ति। ते मार्गे परस्परं वार्तालापम् अपि कुर्वन्ति। केचन बालकाः इति अनेन बालकाः छात्राः कथिताः सन्ति। काश्चन बालिका इत्यनेन बालिका छात्राः सूचिताः सन्ति। बालकाः बालिकाश्च किं कुर्वन्ति? बालकाः बालिकाश्च संलपन्ति। बालकाः बालिकाश्च किं कुर्वन्तः संलपन्ति? बालकाः बालिकाश्च गच्छन्तः संलपन्ति। बालकाः बालिकाश्च कुत्र गच्छन्तः संलपन्ति? बालकाः बालिकाश्च ध्वजारोहणसमारोहे गच्छन्तः संलपन्ति। बालकाः बालिकाश्च कथं गच्छन्तः परस्परं संलपन्ति? बालकाः बालिकाश्च सोत्साहं गच्छन्तः परस्परं संलपन्ति। छात्राणां नामानि एव सन्ति। देवेशः, डेविडः, शुचि, सलीमा, रुचि, तेजेन्द्रः, मेरी, प्रणव। देवेशः वदति, अद्य स्वतन्त्रतादिवसः अस्ति। अस्माकं विद्यालयस्य प्राचार्यः ध्वजारोहणं करिष्यति। हिंदी अर्थ अस्ति, आज स्वतंत्रता दिवस है, हमारे विद्यालय के प्राचार्य ध्वजारोहण करेंगे। अद्य क दिवसः? अद्य स्वतंत्रता दिवसः। ध्वजारोहणं क करिष्यति? ध्वजारोहणं प्राचार्यः करिष्यति। अस्माकम् इति अस्मद्मूलशब्द षष्ठीविभक्ति बहुवचनम् अस्ति। विद्यालयस्य अपि षष्ठीविभक्ति एकवचनम् अस्ति। करिष्यति क्रीधातु लिट्लकार प्रथमपुरुष एकवचनम् अस्ति। छात्राश्च सांस्कृतिककार्यक्रमान् प्रस्तोषयन्ति, अन्ते च मोदकानि मिलिष्यन्ति। हिंदी अर्थ, और छात्र सांस्कृतिक कार्यक्रमों की प्रस्तुति करेंगे और अंत में लड्डू मिलेंगे या मिठाइयाँ मिलेंगी। छात्रा किं करिष्यन्ति? छात्रा सांस्कृतिक कार्यक्रमान् प्रस्तोषयन्ति। छात्राश्च अस्मिन् पदे पदद्वयमस्ति, छात्रा च। सांस्कृतिक कार्यक्रमान् इत्युक्ते नृत्य, गीत, भाषण, नाटकादि कार्यक्रमः।
अस्य द्वितीया विभक्तौ बहुवचने अस्ति। प्रस्तोषयन्ति अर्थात प्रस्तुतिं करिष्यति। लिट् लकार प्रथम पुरुष बहुवचनम अस्ति। अन्ते कानि मिलिशयन्ति, अन्ते मोदकानि मिलिशयन्ति। अन्ते इत्युक्ते कार्यक्रमस्य समाप्तिकाले, मिलिशयन्ति इत्युक्ते लप्स्यन्ते। लिट् लकार प्रथम पुरुषस्य बहुवचनम् अस्ति। तदा डेविडः वदति शुचे जानासि त्वम् अस्माकं ध्वजा कीदृशा। तो डेविड फिर बोलता है, शुचि क्या तुम जानती हो कि हमारा झंडा कैसा है। शुचि इति बालिकायाः नाम अस्ति। शुचि इत्यस्य संबोधने शुचे इति रूपं भवति। तथैव रुचि इत्यस्य संबोधने रुचे भवति। बुद्धि इत्यस्य संबोधने बुद्धे भवति। डेविडा काम पृच्छति, डेविड क्या पूछता है, डेविडा शुचिम पृच्छति। डेविड किसको पूछता है, तो डेविड सूची से पूछता है। डेविडा सूचीम किम पृच्छति, डेविड सूची से क्या पूछता है, डेविडा सूचीम ध्वजस्य विषये पृच्छति। डेविडा किम ज्ञातुम इच्छति, डेविडा ध्वजा कीदृशा इति ज्ञातुम इच्छति। सूची उत्तरं वदति अस्माकं देशस्य ध्वजा त्रिवर्णा अस्ति। डेविडस्य प्रश्नं श्रुत्वा सूची अस्माकं देशस्य ध्वजा त्रिवर्णम इति उत्तरं यच्छति। सूची उत्तर देती है कि हमारे देश का झंडा तिरंगा है। सूची कम प्रति उत्तरम ददाति, सूची किसको उत्तर देती है, सूची डेविडम प्रति उत्तरम ददाति। एका अन्या बालका सलीमा अस्ति। अधुना स वदति रुचे अयं त्रिवर्णा कथम, अयम इत्युक्ते एषा ध्वजा। सलीमा कां पृच्छति, सलीमा रुचिं पृच्छति। सलीमा रुचिं किं पृच्छति, सलीमा रुचिं पृच्छति यत् अयं त्रिवर्णा कथम् अस्ति। तदा रुचि वदति अस्मिन् ध्वजे त्रया वर्णा सन्ति अतः त्रिवर्णा। किं त्वम् एतेषां नामानि जानासि, अस्मिन् ध्वजे कति वर्णा सन्ति, त्रयः वर्णाः। रुचि कं पृच्छति, रुचि सलीमं पृच्छति। रुचि किं ज्ञातुं प्रश्नं करोति, रुचि वर्णानां नामानि ज्ञातुं प्रश्नं करोति। रुचि प्रश्नं श्रुत्वा सलीमम् उत्तरं ददाति अरे केशरवर्णा, श्वेतवर्णा, हरिता च एते त्रया वर्णा सन्ति। रुचि के प्रश्न को सुनकर सलीम उत्तर देता है कि 3 रंग हैं, केसरिया रंग, सफ़ेद रंग और हरा रंग। कति वर्णा सन्ति, त्रया वर्णा सन्ति। प्रथम वर्णा का अस्ति, प्रथम वर्णा केशरवर्णा। द्वितीय वर्णा का अस्ति, द्वितीय वर्णा श्वेतवर्णा। तृतीय वर्णा का अस्ति, तृतीय वर्णा हरितवर्णा। सलीमस्य उत्तरं श्रुत्वा देवेशस्य मनसि काचित् जिज्ञासा ज्ञायते। अतः देवेशः मध्ये प्रश्नं करोति अस्माकं ध्वजे एते त्रया वर्णा किं किं सूचयन्ति। इसी समय देवेश फिर से प्रश्न करता है कि हमारे झंडे में ये तीनों रंग किसके सूचक हैं, किसका प्रतीक है। देवेशः कस्मिन् विषये पृच्छति, देवेशः वर्णानां विषये पृच्छति। देवेशः कं पृच्छति, देवेशः सलीमं पृच्छति। देवेशः किं ज्ञातुम् इच्छति, एते वर्णा किं किं सूचयन्ति इति ज्ञातुम् इच्छति। अस्माकं राष्ट्रध्वजे वर्तमाना त्रया वर्णा किं महत्त्वं सूचयन्ति इति देवेशस्य जिज्ञासा श्रुत्वा सलीमः पुनः उत्तरं ददाति शृणु केशरवर्णा शौर्यस्य, श्वेता सत्यस्य, हरितश्च समृद्धेः सूचकाः सन्ति। तो फिर देवेश के प्रश्न को सुनकर सलीम उत्तर देता है कि सुनो, केसरिया रंग शूरता का, श्वेत रंग सच्चाई का और हरा रंग समृद्धि का प्रतीक है। शृणु इति श्रु धातु लट् लोट् लकारस्य मध्यम पुरुष एकवचनं रूपम् अस्ति। वर्णानां नामानि कानि सन्ति, वर्णानां नामानि केशरवर्णा, श्वेतवर्णा, हरितवर्णा च सन्ति। केशरवर्णा कस्य सूचिका, केशरवर्णा शौर्यस्य सूचिका। श्वेतवर्णा कस्य सूचिका, श्वेतवर्णा सत्यस्य सूचिका। हरितवर्णा कस्य सूचिका, हरितवर्णा समृद्धेः सूचिका। सूची वदति, सूची कहती है किम एतेषां वर्णानाम् अन्यदपि महत्वं वा। फिर सूची पूछती है कि क्या इन रंगों का अन्य भी कोई महत्व है। सूची किम पृच्छति, सूची पृच्छति यत् एतेषां वर्णानाम् अन्यदपि महत्वम् अस्ति वा नास्ति। सूची किं ज्ञातुम् इच्छति, सूची ध्वजस्य वर्णस्य महत्वं विषये अधिकाधिकं ज्ञातुम् इच्छति। डेविडा वदति, सूची के प्रश्न का उत्तर कौन दे रहा है, डेविड। डेविड क्या कहता है, आम कथम न ध्वजस्य उपरि स्थिता केशरवर्णा त्यागस्य उत्साहस्य च सूचिका। उपरी स्थिति इत्युक्ते उपरी वर्तमाना। डेविड कहता है कि हाँ, कैसे नहीं, ध्वज के ऊपर में जो रंग स्थित है केसरिया, वह त्याग का और उत्साह का प्रतीक है।
ध्वजस्य इतोपि अधिकं महत्त्वम् अस्ति। अस्य केशरवर्णात् त्यागस्य अर्थात् समर्पणस्य सूचकः अस्ति तथा उत्साहस्य अर्थात् उद्यमस्य च द्योतकः अस्ति। ध्वजस्य उपरि क वर्णः स्थितः, ध्वजस्य उपरि केशरवर्णः। केशरवर्णः कस्य सूचकः? केशरवर्णः त्यागस्य उत्साहस्य च सूचकः अस्ति। मध्ये स्थितः श्वेतवर्णः सात्विकताया शुचिताया च द्योतकः। बीच में स्थित सफ़ेद रंग सात्विकता और शुचिता अर्थात पवित्रता का प्रतीक है। ध्वजस्य मध्ये क वर्णः स्थितः अस्ति, ध्वजस्य मध्ये श्वेतवर्णः स्थितः अस्ति। श्वेतवर्णः कस्य द्योतकः अस्ति? श्वेतवर्णः सात्विकताया द्योतकः। श्वेतवर्णः पुनः कस्य द्योतकः? श्वेतवर्णः पुनः शुचिताया द्योतकः। सात्विकताया इत्युक्ते शुद्धताया, शुचिताया पवित्रताया द्योतकः सूचकः। अधः स्थितः हरितवर्णः वसुंधराया सुषमाया ऊर्जस्वितायाश्च द्योतकः। नीचे में स्थित हरा रंग जो है वो वसुंधरा की हरियाली का और ऊर्जस्विता का प्रतीक है। ध्वजस्य अन्ते क वर्णः स्थितः, तो नीचे में कौन सा रंग स्थित है? तो ध्वजस्य अन्ते हरिता वर्णः स्थितः अस्ति। हरितवर्णः कस्या द्योतकः? हरितवर्णः वसुंधराया द्योतकः। हरितवर्णः वसुंधरा द्योतकः, हरितवर्णः सुषमाया अभिद्योतकः, ऊर्जस्विताया अभिद्योतकः अर्थात चैतन्य पूर्णता अस्ति। तो इस प्रकार डेविड क्या उत्तर देता है कि झंडे के ऊपर केसरिया रंग त्याग और उत्साह का प्रतीक है, बीच में स्थित सफ़ेद रंग सात्विकता और पवित्रता का प्रतीक है और नीचे स्थित हरा रंग वसुंधरा की हरियाली और चैतन्य पूर्णता का प्रतीक है। तेषु एकः बालकः अस्ति तेजिन्दरः। अधुना तेजिन्दरः वदति शुचे ध्वजस्य मध्ये एकं नीलवर्णं चक्रं वर्तते। इस समय तेजिंदर बोलता है कि सूची झंडे के बीच में एक नीले रंग का चक्र भी तो है। तेजिंदरः काम पृच्छति, तेजिंदरः सूचीं पृच्छति। तेजिंदर किससे पूछता है? तो सूची से पूछता है। स किं पृच्छति? स पृच्छति यत् ध्वजस्य मध्ये एकं नीलवर्णं चक्रम् अस्ति तत् किमर्थम्? सूची वदति आम् आम् इदम् अशोक चक्रम कथ्यते एतत् प्रगति न्यायस्य च प्रवर्तकम्। सूची कहती है हाँ हाँ यह अशोक चक्र है जो कि प्रगति और न्याय का प्रतीक है। आम् आम् इति का वदति? आम् आम् इति सूची वदति। ध्वजस्य मध्ये किं वर्तते? ध्वजस्य मध्ये नीलचक्रं वर्तते। इदं नीलचक्रं किं कथ्यते? इदं नीलचक्रम् अशोकचक्रं कथ्यते। एतत् अशोकचक्रं कस्य प्रवर्तकम् अस्ति? एतत् अशोकचक्रं प्रगते प्रवर्तकम् अस्ति। प्रगति इति इकारान्त स्त्रीलिंग शब्द से षष्ठी विभक्ति एकवचनम्। अशोकचक्रं कस्य प्रवर्तकम्? अशोकचक्रं न्यायस्य प्रवर्तकम्। अग्रिम वाक्यम् अस्ति सारनाथे अशोकस्तम्भः अस्ति तस्मात् एव एतत् गृहीतम्। अशोकस्तम्भः कुत्र अस्ति? अशोकस्तम्भः सारनाथे अस्ति। अशोकस्तम्भात् किं गृहीतम्? अशोकस्तम्भात् अशोकचक्रं गृहीतम्। फिर अगला वाक्य है इस सारनाथ में अशोक स्तंभ है, वहीं से यह चक्र लिया गया है। प्रणवा चक्रस्य विषये वदति अस्मिन् चक्रे चतुर्विंशति अड़ा सन्ति। फिर प्रणव कहता है कि इस चक्र में 24 तीलियाँ हैं। चक्रे कति अड़ा सन्ति? चक्रे चतुर्विंशति अड़ा सन्ति। मेरी वदति, फिर मेरी कह रही है भारतस्य संविधान सभायां 22 जुलाई सप्तचत्वारिंशदधिक-9 तमे वर्षे समग्रतया अस्य ध्वजस्य स्वीकरणं जातम्। तो मेरी कहती है कि भारत की संविधान सभा ने 22 जुलाई 1947 ईस्वी में इस झंडे को स्वीकार किया। भारतस्य संविधान सभायां कस्य स्वीकरणं जातं? भारतस्य संविधान सभायां ध्वजस्य स्वीकरणं जातं। ध्वजस्य स्वीकरणं कस्मिन् वर्षे जातं? 47-9 वर्षे जुलाई मासे जातं। तेजिन्दरः वदति अस्माकं त्रिवर्णा ध्वजा स्वाधीनताया राष्ट्रगौरवस्य च प्रतीका। फिर तेजिंदर कहता है कि हमारा जो झंडा है वो राष्ट्र गौरव और स्वाधीनता का प्रतीक है।
अस्माकं त्रिवर्णध्वजा कस्य प्रतीका? अस्माकं त्रिवर्णध्वजा स्वाधीनताया राष्ट्रगौरवस्य च प्रतीका। अतएव स्वतंत्रता गणतंत्र दिवसे च अस्य ध्वजस्य उत्तोलनं समारोहपूर्वकं भवति। इसलिए स्वतंत्रता दिवस में और गणतंत्र दिवस में इस झंडे को समारोहपूर्वक फहराया जाता है। स्वतंत्रता दिवसे कस्य उत्तोलनं भवति? स्वतंत्रता दिवसे ध्वजस्य उत्तोलनं भवति। ध्वजस्य उत्तोलनं पुनः कथा भवति? ध्वजस्य उत्तोलनं पुनः गणतंत्र दिवसे भवति। ध्वजस्य उत्तोलनं कथं भवति? ध्वजस्य उत्तोलनं समारोहपूर्वकं भवति। एवं प्रकारेण त्रिवर्णध्वजस्य गौरवं श्रुत्वा सर्वे घोषणां कुर्वन्ति, जयतु त्रिवर्णध्वजा जयतु भारतं। कः जयतु? त्रिवर्णध्वजा। किं जयतु? भारतं जयतु। धन्यवादः।